ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो मम नमस्काराः। अयम् अस्माकं चतुर्थः पाठः इति अहं भावयामि। के आगतवन्तः? अस्तु, प्रतिभा भगिनी अस्ति, राधिका भगिनी अस्ति, सत्यप्रेमा भगिनी अपि उपस्थिता अस्ति। इदानीं राधिका भगिनी कः क्लेशः? तर्हि राधिका भगिनी, भवत्या कः शब्दः वक्तव्यः? नकारान्त पुल्लिङ्गः गुणिन् शब्दः। तु पूर्वस्मिन् पर्याये अहं पुनरेकवारं उक्तवान् वा अपरः शब्दः वक्तव्यः इति? नैव सूचितवान्। अस्तु, गुणिन् शब्दः एव भवतु। अहं मम दृश्यफलकं दर्शयामि, तदनन्तरं आरम्भं करोतु भगिनि। नकारान्तः गुणिन् शब्दः गुणिनः हे गुणिन् हे गुणिनौ हे गुणिनः गुणिनं गुणिनौ गुणिनः गुणिना गुणिभ्यां गुणिभिः गुणिने गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिनोः गुणिनां गुणिनि गुणिनोः गुणिषु। अधुना वाक्यानि। प्रथमं वाक्यं गुणिनां पुस्तकानि अहं पठामि। गुणिनां षष्ठी विभक्ति महोदय। गुणिनां पुस्तकानि अहं पठामि। सर्वे अन्ये म्यूट् मध्ये तिष्ठन्तु, नो चेत् अन्येषां बाधा भवति। साधुवाक्यम्। अत्र गुणिनाम् इति षष्ठी विभक्तिः, बहुवचनं रूपं। साधु। अग्रे भगिनि। द्वितीयं वाक्यं गुणिषु उत्तमाः विचाराः अस्ति। गुणिषु सप्तमी 7.3। गुणिषु किम् अस्ति? गुणिषु सप्तमी बहुवचन। वाक्यं किम् अग्रे? गुणिषु उत्तमाः विचाराः अस्ति। उत्तमाः विचाराः सन्ति महोदय। उत्तमः विचारः अस्ति। ओके महोदय। उत्तमः विचारः अस्ति, उत्तमाः विचाराः सन्ति, किन्तु मम संशयः अस्ति। एकनिमिषं, तत्र अहम् एकवारं पश्यामि कुतः शब्दः आयाति इति। अस्तु, गुणिषु इदानीं विचारः पुरुषस्य अन्तः भवति वा, विचाराः पुरुषसम्बद्धाः भवति वा इति। उत्तमः विचारः, तस्मिन् उत्तमः विचारः। अत्र भगिनी अहं चिन्तयामि अत्र षष्ठी विभक्तिः एव प्रयोक्तव्या इति। गुणिनां तेषां जनानाम् उत्तमाः विचाराः भवन्ति इति। अत्र सप्तमी विभक्तिः, एकनिमिषम् अत्र दर्शयामि। सप्तमी विभक्तिः, अस्य विभक्तेः कः अर्थः?
सप्तमी विभक्तेः कः अर्थः अस्माकं परिचयपुस्तके सूचितम् अस्ति तत्र सप्तमी विभक्तेः कः अर्थः दर्शितः अस्ति पेज नंबर 5 राधिका भगिनी पेज नंबर 5 परिचय पुस्तकदल्लि सप्तमी विभक्ति कः अर्थः तत्र ಆಧಾರವಾಚಕ ಪದಕ್ಕೆ ಕಾಲವಾಚಕ ಪದಕ್ಕೆ ಸಮುದಾಯದಿಂದ ಯಾವುದಾದರೊಂದನ್ನು ಬೇರ್ಪಡಿಸಿದಾಗ तर्हि अत्र संबंधे षष्टि इति षष्टि विभक्तेः प्रयोगः एव उचितः इति अहं भावयामि अतः गुणिनां विचाराः उत्तमाः इति गुणिनां विचाराः उत्तमाः इत्येव वाक्यं शुद्धतरम् इति भावयामि तृतीयं वाक्यं प्राचीन भारतदेशे अनेकान् गुणिनः आसन् प्राचीन भारतदेशे अनेके गुणिनः आसन् अनेके गुणिनः आसन् अत्र अनेक शब्दः सर्वनाम शब्दः अस्ति सर्वनाम शब्दः नाम तस्य रूपाणि कथं महोदय अनेकान् गुणिनः भवन्ति इति एकवारं दर्शयामि भवती किम् उक्तवती अनेकान् इति वा अत्र एकवारं पश्यतु अनेकः अनेकौ अनेके इति बहुवचने यतः सर्वः सर्वौ सर्वे सर्वं सर्वौ सर्वान् तद्वत् अनेकः अनेकौ अनेके अनेकम् अनेकौ अनेकान् अतः वाक्ये प्राचीन भारतदेशे अनेके गुणिनः आसन् इति शुद्धं वाक्यम् अत्र का विभक्तिः किं वचनं गुणिनः राधिका भगिनी गुणिनः तृतीय विभक्ति बहुवचन तृतीया विभक्तिः कथं अല്ല प्रथम विभक्ति बहुवचन प्रथमा विभक्तिः बहुवचनं अग्रिमं चतुर्थं वाक्यं गुणी सर्वदा सत्यं वदति गुणी 1.1 गुणी सर्वदा सत्यं वदति साधु गुणी सर्वदा सत्यम् अत्र किं 2.1 भवति वा गुणी इत्येव किल पदं गुणी 1.1 महोदय प्रथमा विभक्तिः एकवचनं साधु पंचमं वाक्यम् अहं गुणिनः उत्तमं गुणम् अध्ययनं करोमि गुणिनः षष्टि एकवचनं गुणिनः उत्तमं गुणम् अध्ययनं करोमि उत्तमम् अध्ययनं करोमि अत्र अहं वाक्यद्वयं दर्शयामि भवती किञ्चित् चिन्तयतु राधिका भगिनी अहं पाठं पठामि इति एकं वाक्यम् अहं पाठस्य पठनं करोमि इति द्वितीयं वाक्यं पुनरेकवारं वदामि अहं पाठं पठामि अहं पाठस्य पठनं करोमि वाक्यद्वयमपि
समानम् अर्थं बोधयति, किन्तु प्रथमे वाक्ये क्रियापदमस्ति पठामि इति, द्वितीये वाक्ये क्रियापदमस्ति करोमि इति। एवं दर्शयामि। अहं पत्रं लिखामि, अहं पत्रस्य लेखनं करोमि, अहं पत्रस्य लेखनं करोमि। अत्र लिखामि इति क्रियापदम्, अत्र करोमि इति क्रियापदं, किन्तु लेखनं करोमि इति क्रियापदम्। एवमेव अत्रापि किञ्चित् परिवर्तनं कर्तव्यम्। अहं गुणिनः उत्तमस्य गुणस्य अध्ययनं करोमि, अथवा अहं गुणिनः उत्तमं गुणम्, अत्र अपरं क्रियापदम् अधीये इति क्रियापदम्। यथा पठामि इज इक्वल टू पठनं करोमि, लिखामि इज इक्वल टू लेखनं करोमि, धावामि धावामि इज इक्वल टू, कुतः शब्दः आयाति, नास्ति, धावामि धावामि इज इक्वल टू किं राधिका भगिनी? लिखामि इज इक्वल टू लेखनं करोमि, लिखामि एतदेव भिन्नरीत्या लेखनं करोमि। धावामि धावनं करोमि, धावनं करोमि। एवमेव पचामि पचनं करोमि, पाकं करोमि, पाकं करोमि अथवा पचनं करोमि, पाकं करोमि, पचनं करोमि, तदपि साधु। एवमेव अधीये, अधीये इज इक्वल टू अध्ययनं करोमि, अध्ययनं करोमि। अत्र अधीये इति आत्मनेपदी धातुः अस्ति, अधीये आत्मनेपदी धातुः अस्ति, अतः तत्र। एवमेव वन्दे इज इक्वल टू वन्दनं करोमि, वन्दनं करोमि। वन्दे अखण्ड अधीये अखण्ड क्रियापद, अधीये वन्दे, अधीये इति आत्मनेपदी धातुः अस्ति, तस्य रूपाणि अपि अहम् एकवारं दर्शयामि। अधीये अत्र कः धातुः, कानि रूपाणि इति दर्शयामि। अत्र किम् इति शृण्वन्तु। धातु अस्ति इ, धातु अस्ति केवलम् इ इति, किन्तु अत्र किञ्चित् वैशिष्ट्यम् अस्ति। किञ्चित् राधिका भगिनी म्यूट् मध्ये तिष्ठतु, भवत्याः सकाशात् एव अधिका ध्वनिः। भगिनी एकवारं सर्वे शृण्वन्तु, अनन्तरम् अवकाशं ददामि प्रश्नं कर्तुं। सर्वान् म्यूट् मध्ये स्थापितवान्, अनन्तरम् अवकाशं कल्पयामि प्रश्नान् प्रष्टुम्। अत्र किम् अस्ति? इ इति कश्चन धातुः अस्ति। इ यथा पट् पठति तथा इ इति कश्चन धातुः, किन्तु अस्य धातोः प्रयोगः सर्वदा अधि इति उपसर्गेण सहितः एव भवति। अतः अधि प्लस इ तत्र लट्लकार रूपम् अस्ति अधीते, अधीयाते, अधीयते, वन्दते, वन्देते, वन्दन्ते, तद्वत्। अधीशे, अधीयाथे, अधीध्वे, अधीये, अधीवहे, अधीमहे इति रूपाणि। अत्र अधीये इत्यस्य
धातुरूपस्य कः अर्थः? अध्ययनं करोमि, अधीते अध्ययनं करोति इति अर्थः। अत्र कः धातुः? इ इति धातुः। कः उपसर्गः? अधि इति उपसर्गः। लट्लकारे उत्तमपुरुषे एकवचने अधीये इति रूपम्। अधीये इत्यस्य कः अर्थः? अध्ययनं करोमि इति अर्थः। अधुना राधिका भगिनी, विषयः स्पष्टः वा? अन्म्यूट् कृत्वा। तर्हि अत्र इदानीम् अत्र प्रश्नः भवति, अधीये अध्ययनं करोमि। अत्र कश्चन प्रश्नः भवति, कस्य अध्ययनं करोमि इति प्रश्नः। ग्रन्थस्य अध्ययनं करोमि, शास्त्रस्य अध्ययनं करोमि, तथैव उत्तमस्य गुणस्य अध्ययनं करोमि। उत्तमस्य गुणस्य अध्ययनं करोमि। तत्र पुनः प्रश्नः, कस्य उत्तमस्य गुणस्य अध्ययनं करोमि? गुणिनः उत्तमस्य गुणस्य अध्ययनं करोमि। अतः वाक्यम् अत्र षष्ठी विभक्तेः प्रयोगं कृत्वा अहं गुणिनः उत्तमस्य गुणस्य अध्ययनं करोमि। नो चेत् मास्तु अहम् अधि उपसर्गयुक्त ई धातोः प्रयोगमेव कर्तुम् इच्छामि चेत् अहं गुणिनः उत्तमं गुणम् अधीये इति साधुवाक्यं भवति। अधुना प्रश्नस्य अवकाशः अस्ति। यदि कस्यचित् जनस्य प्रश्नः अस्ति चेत् अन्म्यूट् कृत्वा पृच्छन्तु माम्। Mahodaya, there's a lot of disturbance. Sorry, we are not able to hear you clearly. I think somebody is not muting. Yeah, somebody. I think Radhika Bhagini needs to mute because there's a lot of background noise from her side. Yeah. Whenever, okay. Aduna astu. Pratibha Bhagini, kaha prashnaha? Namaskara Mahodaya. Namaskaraha. मम द्वे प्रश्नौ स्तः। भवान् एतत् धावामि, धावनं करोमि, पचामि, पाचनं करोमि इति लिखितवान् किल? धावनस्य अन्यत् एकः अर्थः अस्ति एव, दन्तधावनम् अपि वयं वदामः किल? द्वितीयः प्रश्नः कः? पचामि इति शब्दस्य अर्थः कृष्ण वदति किल भगवद्गीतायां, पचाम्यन्नं चतुर्विधम्। अत्र पाकं न करोति, पचनं डैजेशन् करोति इति अपि भवति वा? तर्हि प्रतिभा भगिन्याः प्रश्नद्वयमपि साधु अस्ति। अन्येषां कृते स्पष्टीकरोमि, प्रश्नद्वयमपि स्पष्टीकरोमि। इदानीं भगिनी पृच्छति धावामि, अत्र कः धातुः अस्ति? धाव् इति धातुः अस्ति। अस्य धातोः कः अर्थः इति एकवारं धातुपाठे पश्यामः। कः अर्थः धातुपाठे लिखितः इति? तर्हि धाव् इति धातुः अत्र सर्वेषां कृते दृश्यते इति अहं मन्ये। धाव्, धावु, अत्र अर्थः निर्दिष्टः अस्ति, गतिशुद्ध्योः। गतिशुद्ध्योः अत्र सप्तमी विभक्तिः द्विवचनं रूपं गति शुद्धि गतिशुद्ध्योः इति। अस्य कः अर्थः? तर्हि धाव् इति धातोः अर्थद्वयम् अस्ति। प्रथमः अर्थः अस्ति गतौ, द्वितीयः अर्थः अस्ति शुद्धौ इति। शुद्धौ इति, क्षम्यतां सम्यक् टङ्कणं करोमि। शुद्धौ इति अर्थद्वयमस्ति धाव् इति धातोः। अत्र गतौ सर्वदा एतं विषयं भवन्तः स्मरन्तु। संस्कृतकोशेषु पुनश्च संस्कृतवाङ्मये यत्
यत्र यत्र अर्थनिर्देशः क्रियते, यत्र अर्थः कथ्यते सः अर्थः सप्तमी विभक्ति रूपम् उपयुज्य दर्श्यते। इदानीम् एकम् उदाहरणं वदामि। किम् अत्र वृक्षः इति पश्यामः। वृक्ष इति एकं पदमस्ति कोशे। अस्य पदस्य प्राचीनकोशेषु अस्य पदस्य अर्थः कथं दर्श्यते इति एकवारम् अहं वाचस्पत्यं तादृशेषु कोशेषु एकवारं दर्शयामि। वाचस्पत्यम् अस्तु तर्हि तरु अन्यत् पदं स्वीकरोमि यत्र सुलभं भवेत् अस्माकं कृते। अत्र पश्यन्तु सर्वे, तरु इति पदस्य अर्थः वृक्षः इत्येव, किन्तु अत्र वृक्षः इति न लिखितं, वृक्षे इति लिखितं। वृक्षे इति सप्तमी विभक्ति रूपम् अस्ति। तस्मिन् अर्थे अस्य पदस्य प्रयोगः भवति। Taru, the word taru is used in the meaning of the word vrukshah. Atah atra vrukshe iti saptami vibhaktehe prayogah krutah yatra taru padasya artha nirdeshah, where the meaning of taru is indicated. This is the style in which the meaning is indicated in Samskrita kosheshu. Okay, so that's why atra धाविति धातोः अर्थद्वयं गतौ शुद्धौ। गतौ नाम अत्र रन्निंग इत्यस्मिन् अर्थे, रन्निंग इत्यस्मिन् अर्थे। शुद्धौ इत्यत्र तु क्लेन्सिंग इत्यस्मिन् अर्थे। अतः संस्कृत संभाषण शिबिरेषु अहं दन्तधावनं करोमि इति वाक्यस्य प्रयोगः शिक्ष्यते। अत्र क्लेन्सिंग क्लीनिंग इत्यस्मिन् अर्थे अस्ति। तर्हि प्रथम प्रश्नस्य उत्तरं प्राप्तं वा भगिनी? प्रतिभा भगिनी? भवती म्यूट मध्ये अस्ति वा? नमस्कारः महोदय, इदानीं स्पष्टम् अभवत्, अवगतम्। प्रथम प्रश्नस्य इदानीं तथैव द्वितीय प्रश्नस्यापि उत्तरं पश्यामः। अत्र पचामि, अत्र मूलधातुः कः इति एकवारं पुनः धातुपाठे वयम् अवलोकयामः। पचामि, अत्र किम् अस्ति? पच्। पच् इति धातुः, किन्तु अर्थः तु एकः एव अर्थः अत्र सूचितः, पाके इति एकः एव अर्थः सूचितः, पाके इति। तर्हि अत्र लिखामि पच् इति धातुः, क्षम्यताम्, पच् इति धातुः, अस्य धातोः एकः एव अर्थः, सः अर्थः अस्ति पाके। इत्युक्ते अत्र कुकिंग इत्यस्मिन् अर्थे एव अस्य धातोः प्रयोगः भवति। किन्तु भगिनी वदति भगवद्गीतायां तत्र अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापन्न समायुक्तः पचामि अन्नं चतुर्विधम्। तत्र तु भगवान् श्रीकृष्णः पाककार्यं कुकिंग तु न करोति, चतुर्विधम् अन्नस्य भक्षणं करोति इति तत्र प्रायः इष्टार्थः। धातुपाठे अयं द्वितीयः विषयः यदहं स्पष्टीकर्तुम् इच्छामि। धातुपाठे प्रसिद्धः अर्थः एव सूचितः भवति। धातुपाठ इज नेवर कंक्लूसिव, इट इज ओनली indicative. The meanings given in Dhatupata like Pake, it is only indicative, predominant meaning. It is not a conclusive meaning of that particular Dhatu. The same Dhatu will have multiple meanings, and that we will know only when we read Sahityam, literature. When I say literature, Mahabharatam, Ramayanam, Bhagavad Gita, Stotrani, then only we gain the multiple meanings of various Dhatu Rupas. So in this case, Bhagini is very correct when she says that pachami also refers to digesting. In that shloka in Bhagavad Gita, aham vaishvanaro bhutva
पचामि अन्नं चतुर्विधं तत्र पचामि नाम I digest the food इत्येव तत्र अर्थः स्वीकर्तव्यः। आयुर्वेद शास्त्रे यत्र डाइजेशन विषये श्लोकाः उक्ताः तत्र अपि पच् धातुः प्रयुक्तः अस्ति। पच् धातुतः निष्पन्नानि पदानि एव तत्र प्रयुक्तानि। अतः ज्ञायते यत् पच् इति धातोः कुकिंग इति प्रधानम् अर्थः, किन्तु अपराः अपि अर्थाः सन्ति। भगिनी स्पष्टं वा? प्रतिभा भगिनी अवगतं महोदय, धन्यवादाः। स्पष्टतया भवता उक्तम्। इदानीं तत्र हस्तोन्नयनं नागरत्ना भगिन्याः आसीत्, तत्तु केवलं शब्दः आगच्छति सर्वे म्यूट् मध्ये तिष्ठन्तु इति वक्तुमेव इति अहं चिन्तयामि। अस्तु, तर्हि एतानि सर्वाणि वाक्यानि उत्तमतया उक्तानि राधिका भगिन्या। अस्तु, अग्रे गच्छामः। तर्हि प्रतिभा भगिनी, भवत्या वक्तव्यः शब्दः कः? शब्दः। अस्तु, वदति वा? तस्य अभ्यासं कुर्मः वा? आमां कुर्मः। राजन्। राजन् शब्दस्य राजा, राजानौ, राजानः, हे राजन्, हे राजानौ, हे राजानः, राज्ञा, राजानौ, राजभिः। अग्रे राज्ञः, राजभिः। एतत् द्वितीया विभक्ति राजानं, राजानौ, राज्ञः। तृतीया राज्ञा, राजभ्यां, राजभिः। चतुर्थी राज्ञे, राजभ्यां, राजभ्यः। पंचमी राज्ञः, राजभ्यां, राजभ्यः। षष्ठी राज्ञः, राज्ञोः, राज्ञा। सप्तमी राज्ञी च राज्ञी, राज्ञोः, राजसु। तर्हि इदानीं वाक्यरचनां कुर्मः। चिन्तितानि वा वाक्यानि कानिचन? कृतं महोदय। प्रथमवाक्यं तर्हि उच्यताम्। रघु नाम एकः राजा इक्ष्वाकुवंशे बभूव। रघु नाम एकः राजा इक्ष्वाकु वंशे बभूव। सम्यक् लिखितं वा मया? रघु पश्चात् नाम दीर्घ अस्ति। नाम ह्रस्व एव भवति वा महोदय? रघुः नाम एकः राजा इक्ष्वाकु वंशे बभूव। एवमपि साधु। रघुः नाम एकः राजा इक्ष्वाकु वंशे बभूव। अस्तु, एवमेव भवतु। द्वितीयवाक्यं राज्ञां ऋषिः राजर्षिः इति भवति। उत्तमं। राज्ञां ऋषिः राजर्षिः इति भवति। साधु। अत्र का विभक्तिः, किं वचनम्? राज्ञां षष्ठी विभक्ति, बहुवचनम्। उत्तमम्। अग्रे तृतीयवाक्यं राज्ञः पुत्र बहु सुन्दरः, वीर्यवान्, बुद्धिमान् च आसीत्। राज्ञः पुत्रः बहु सुन्दरः, वीर्यवान्,
बुद्धिमान् वीर्यः वीर्यवान् च आसीत् साधु षष्ठी विभक्तिः एकवचनं सम्यक् चतुर्थवाक्यं रचितं वाक्यं हे राजन् भवान् सर्वज्ञः इति सर्वे वदन्ति सर्वज्ञः इति सर्वे वदन्ति हे राजन् भवान् सर्वज्ञः इति सर्वे वदन्ति साधु अत्र सम्बोधनं पञ्चमवाक्यं कुन्तिभोजः पुनः भगिनी कुन्तिभोजः शूरसेनः शूरसेनः द्वे राजानौ कुन्त्याः किं द्वे राजानौ तदग्रे किं कुन्त्याः जनकौ आस्ताम् कुन्तिभोजः शूरसेनः द्वे राजानौ कुन्त्याः जनकौ आस्ताम् तत् कथं पितृद्वयं शूरसेनः भोजस्य कृते कुन्तीं दत्तवान् पुत्रीरूपेण अस्तु अस्तु तर्हि अत्र राजानौ इति पुल्लिङ्गपदं किल तर्हि अत्र द्वौ इति भवेत् यतोहि पुल्लिङ्गे द्वौ स्त्रीलिङ्गे द्वे नपुंसकलिङ्गे द्वे अतः अत्र द्वौ इति भवेत् कुन्त्याः जनकौ आस्ताम् उत्तमं तर्हि अत्र किं प्रथमा विभक्तिः द्विवचनम् च इति अपि लेखितुं शक्यते वा इतोपि सन्ति वा वाक्यानि द्वौ राजानौ च इति भवेत् पुनः तत्र च इति इत्यपि भवेत् इति द्वौ राजानौ कुन्त्याः जनकौ आस्ताम् नागरत्ना भगिनी प्रयत्नं करोति वा एकं वाक्यं वक्तुं राजन् शब्दः no गुणीन् शब्द I had done अस्तु तो सः गुणी अस्ति सः गुणी अस्ति सः गुणी अस्ति प्रथमा विभक्ति एकवचनं गुरुः गुणीं शिष्यं प्रशंसति अत्र किं गुरुः गुणीं शिष्यं प्रशंसति द्वितीया विभक्ति एकवचनं अत्र किञ्चित् परिवर्तनम् अत्र रूपम् अस्ति गुणिनम् इति गुणीम् इति रूपं नास्ति गुणिनम् गुणिनं गुणिनं शिष्यं प्रशंसति गुणिना जनेन सह मित्रतां कुरु
अत्र मित्रत्वं कुरु अथवा मित्रतां कुरु मित्रताम् और मित्रत्वं कुरु कुरु साधु इति चतुर्थी विभक्ति गुणिने जनाय धनं देहि गुणिने जनाय धनं देहि देहि साधु गुणिने इति चतुर्थी विभक्तिः एकवचनम् उत्तमम् इति पंचमी विभक्ति अस्ति गुणिनः जनात् उपदेशं स्वीकुरु गुणिनः जनात् उपदेशं स्वीकुरु साधुवाक्यम् इति पंचमी विभक्ति एकवचनं षष्ठी विभक्ति अस्ति सः गुणिनः पुत्रः अस्ति सः गुणिनः पुत्रः अस्ति इति सप्तमी विभक्ति गुणीषु जनेषु श्रद्धां कुरु तत्र किं रूपं गुणीषु अथवा गुणिषु जनेषु श्रद्धां कुरु साधुवाक्यं गुणिषु तत्र सप्तमी बहुवचनम् इति संबोधना वाक्य हे गुणीन् अगच्छ हे गुणीन् अगच्छ आगच्छ नाम अत्र आगच्छतु इति अर्थः समीपम् आगच्छतु इति हे गुणीन् आगच्छ तत्र आ इति उपसर्गः तदनन्तरं गम धातु हे गुणीन् आगच्छ अत्र संबोधन साधु महान् प्रयासः महान् सन्तोषः उत्तमं कार्यं कृतं भवत्या the remaining I will do and गणे स्थापयतु यदा अहम् अवकाशं प्राप्नोमि गणे अपि अहं स्पष्टं कर्तुं दोषनिवारणं कर्तुम् अहं सर्वदा सन्नद्धः अस्मि धन्यवादः तर्हि अग्रे कस्य अवकाशः भवतु राधिकायाः समाप्तः प्रतिभा भगिन्याः समाप्तः नागरत्ना भगिन्याः समाप्तः सत्यप्रेमा भगिन्याः अपि समाप्तः तर्हि अन्ये न आगतवन्तः पाठार्थं किमर्थम् इति मया चिन्तनीयम् अद्य अटेण्डेन्स् 30% अस्ति 3 out of 10 प्रायः पर्वदिनानि सन्ति गृहे अन्यानि कार्याणि भवन्ति अतः जनाः न आगतवन्तः अस्तु तद् भवतु किमपि नेट्वर्क् इश्यू अण्ड् औट् आफ् स्टेशन् भवतु पर्वदिनानि किल तर्हि अद्य किं कुर्मः सर्वेषां हस्ते परिचयस्य पाठ्यपुस्तकम् अस्ति वा परिचयपुस्तकम् अस्ति वा सर्वेषां हस्ते आम् अस्ति अस्तु मास्तु अहम् अन्यत् किमपि चिन्तयामि क्षम्यताम् अन्यत् किमपि चिन्तयामि किञ्चित् धातूनामपि अभ्यासं कुर्मः तर्हि राधिका भगिनी सत्यप्रेमा भगिनी किमपि एकं क्रियापदं वदतु यत्किमपि एकं क्रियापदं तत्र अनम्यूट कर्तव्यम् अनम्यूट करोतु भगिनी लिखति अस्तु तर्हि अहं लिख् धातोः रूपाणि दर्शयामि सर्वेषु लकारेषु लिख् धातुरूपाणि उपयुज्य वाक्यरचनां कुर्मः लिख् इति धातुः आदौ लिख् इति धातोः कः अर्थः धातुपाठे कः अर्थः इति पश्यामः अक्षरविन्यासे इति
अक्षरविन्यासे इति अर्थः अस्ति। इत्युक्ते अक्षरविन्यासे इत्यस्य कः अर्थः इत्युक्ते टु रैट् इत्यपि अस्ति, टु ड्रा इत्यपि अस्ति, टु स्क्रिबल् इत्यपि अस्ति। बहवः अर्थाः सन्ति अक्षरविन्यासे। अस्तु, तर्हि अत्र लट्लकारस्य रूपाणि सन्ति। लट्लकारस्य रूपाणि सत्यप्रेमा भगिनी वाक्यं लट्लकारस्य रूपम् उपयुज्य वाक्यद्वयम्। अहं लिखामि, लिखन्ति। इदानीम् अहं लिखामि इत्येव वाक्यं स्वीकुर्मः। तदेव वाक्यम् इतोपि तस्य दैर्घ्यं सम्पादनीयम्। अहं किं लिखामि? अहं पाठं लिखामि। अहं किमर्थं पाठं लिखामि? ज्ञानेन पाठं लिखामि। ज्ञानार्थं। किमर्थं? ज्ञानार्थम्। अहं ज्ञानार्थं पाठं लिखामि। अस्तु, द्वितीयं वाक्यं किम्? ते पाठं लिखन्ति। ते कुत्र पाठं लिखन्ति? ते गृहे पाठं लिखन्ति। गृहे पाठं लिखन्ति। ते गृहे किं पाठं लिखन्ति? गृहपाठे गृहं लिखन्ति। गृहे गृहपाठं लिखन्ति। अस्तु, उत्तमं। भवती एकवारं लट्लकारस्य सर्वाणि रूपाणि वदतु भगिनी। लिखति, लिखतः, लिखन्ति, लिखसि, लिखतः, लिखत, लिखामि, लिखावः, लिखामः। अस्तु, इदानीं लृट्लकारः। लृट्लकारस्य कः अर्थः? Future tense. भविष्यत्कालः। लृट्लकारः भविष्यत्कालः। भविष्यत्कालः। वाक्यानि वदतु सत्यप्रेमा भगिनी। अहं लेखनं लेखिष्यामि। अहं लेखनं लेखिष्यामि। अत्र अहं किञ्चित् स्पष्टीकरोमि। सर्वे म्यूट् मध्ये तिष्ठन्तु। किञ्चित् अहं स्पष्टीकरोमि। अहं लेखनं लेखिष्यामि। अहम् इत्यस्य कः अर्थः? ऐ इति अर्थः। तर्हि उभयत्र समानः अर्थः, ऐ इत्येव। लेखिष्यामि इत्यस्य कः अर्थः? विल् रैट् इति अर्थः। इत्युक्ते भविष्यत्काले, अधुना न लिखामि, कदाचित् अग्रे, श्वः वा परश्वः वा कदाचित्, नो चेत् अद्यैव रात्रिकाले वा इति अर्थः। विल् रैट् इति अर्थः। अत्र लेखनम् इत्यस्य कः अर्थः? लेखम् इत्यस्य कः अर्थः? लेखनम् इत्यस्य अर्थः रैटिङ्ग् इति। लेखः इत्यस्य अर्थः आर्टिकल् इति, अथवा एस्से यत्किमपि। अतः साधुवाक्यं भवति अहं लेखं लेखिष्यामि इति। अहं लेखनं लेखिष्यामि इति असाधुवाक्यं भवति। अहं लेखं लेखिष्यामि। लेखनं नाम लेखनक्रिया, लेखनभावः इत्युक्ते साक्षात् लेखनक्रिया, रैटिङ्ग् इति अर्थः भवति। लेखं नाम यद् लिख्यते, दट् विच् इस् रिटन्, आर्टिकल् वा एस्से वा यत्किमपि भवतु, अथवा न्यूस् रिपोर्ट् वा, तस्य कृते लेखः इति पदं। द्वितीया विभक्तौ लेखम् इति रूपं। रामः रामं, लेखः लेखम्। अहं लेखं लेखिष्यामि। अहं लेखनं
अथवा अत्र लेखनम् इति पदमेव भवेत् चेत् अहं लेखनं करिष्यामि इत्यस्य कः अर्थः? I will do writing I will in the future इति अर्थः. भविष्यत् काले I will do writing इति अर्थः. do the writing. I will do the writing इति अर्थः. सत्यप्रेमा भगिनी, लेखनं लेखम् इति पदद्वयस्य व्यत्यासः अवगतः वा? अनम्यूट कृत्वा वक्तव्यम्. अवगतम्. इतोपि एकं वाक्यं भगिनी. तत्र किमर्थं प्रतिध्वनिः आयाति? सत्यप्रेमा भगिनी, तत्र यन्त्रद्वयम् अस्ति वा? न महोदय, कुत्रापि न. तेषां कृते are you all hearing echo or only I am hearing that echo? Oh, even I'm hearing the echo. Even I'm hearing it. भगिनी वदतु. लृट्लकारः. दौ पुस्तकं लेखिष्यामि. प्रथमं पदं किं तत्र वाक्ये? दौ पुस्तके द्वे इति भवति. द्वे पुस्तके लेखिष्यामि. अस्तु, द्वे पुस्तके लेखिष्यामि. इदानीं राधिका भगिन्याः अवसरः भवतु. राधिका भगिनी. महोदय. लोट् लकारस्य रूपाणि उपयुज्य आदौ लोट् लकार रूपाणि एकवारं वदतु, तदनन्तरं वाक्यरचनां करोतु. लिखतु लिखतां लिखन्तु, लिख लिखतं लिखत, लिखानि लिखाव लिखाम. रामः संस्कृतपाठं लिखतु. कः लिखतु? संस्कृतपाठं. कः संस्कृतपाठं लिखतु? रामः. अस्तु, रामः संस्कृतपाठं लिखतु. साधु. वयं श्लोकं लिखामः. वाक्यम्. अस्य वाक्यस्य कः अर्थः? वयं श्लोकं लिखामः इत्यस्य कः अर्थः? ನಾವು ಶ್ಲೋಕವನ್ನು ಬರೆಯೋಣ. ವೆರಿ ಗುಡ್. साधु. इतोपि एकं वाक्यं. शालायां छात्राः पाठं लिखन्तु. कः अर्थः वाक्यस्य? ಶಾಲೆಯಲ್ಲಿ ವಿದ್ಯಾರ್ಥಿಗಳು ಪಾಠವನ್ನು ಬರೆಯಲಿ. उत्तमम्. इदानीं लङ् लकारः. अलिखत् अलिखताम् अलिखन् अलिखः अलिखतम् अलिखत अलिखम् अलिखाव अलिखाम. ह्यः
अहं संस्कृतपाठं अलिखम्। साधु। ह्यः अहं संस्कृतपाठम् अलिखम्। प्रपरह्यः प्रपरह्य वयं पद्यम् अलिखाम। मध्यमपुरुषस्य रूपाणि उपयुज्य वाक्यरचना क्रियताम्। शालायां रामः लक्ष्मणः च पद्यानि अलिखताम्। अलिखताम्। रामः लक्ष्मणः च किम् अलिखताम्? पद्यानि अलिखताम्। इदानीं मध्यमपुरुषस्य प्रयोगः कर्तव्यः। अलिकः, अलिखतम्, अलिखत। इतः किमपि एकं रूपं स्वीकृत्य वाक्यं वदतु भगिनि। ऋषि वाल्मीकिः अलिखः अलिखः अलिखत्। किं तद् वाक्यं? ऋषि वाल्मीकिः रामायणमहाग्रन्थम् अलिखत्। अलिखत् इति तत्तु साधु, किन्तु अत्र अहम् इच्छामि मध्यमपुरुषः। एतत्तु प्रथमपुरुषः। अलिखत्, अलिखताम्, अलिखन्। मध्यमपुरुषः अस्ति अलिकः, अलिखतम्, अलिखत। मध्यमपुरुषपदम् उपयुज्य वाक्यं श्रोतुम् इच्छामि। त्वं श्लोकः अलिखः। त्वं श्लोकम् अलिखः। साधु। त्वं श्लोकम् अलिखः। अस्तु। इदानीं त्वं पठ्यम् अलिखः। त्वं पठ्यम् अलिखः। पाठ्यं पठ्यम् उभयमपि साधु। अलिखः। विधिलिङ्गलकाररूपाणि राधिका भगिनी एकवारं वाचयतु। लिखेत्, लिखेतां, लिखेयुः, लिखेः, लिखेतं, लिखेत, लिखेयं, लिखेव, लिखेम। राधा संस्कृताभ्यासं संस्कृतव्याकरणं लिखेद्। कः अर्थः वाक्यस्य? राधा संस्कृत बರೆಯಬಹುದು। अत्र विधि ಬರೆಯಬಹುದು। बरेयल्पडुत्तदे इत्यस्य कः अर्थः? भाषया कोऽपि वदतु। ಇಂಗ್ಲಿಷ್ ಅಲ್ಲಿ ಹೇಳ್ಬೇಕಂದ್ರೆ ಹೆಂಗೆ? ರಾಧಿಕಾ ಭಗಿನಿ ಇಂಗ್ಲಿಷ್ ಅಲ್ಲಿ ಹೇಳ್ಬೇಕಂದ್ರೆ ಆಗತ್ತಾ? ಹೌದಾ?
लिखेत् इत्यस्य अर्थः अस्ति प्रतिध्वनिः आगच्छति अत्र लिखेत् इत्यस्य अर्थः शुड डू माडलेबेकु ಅಂತ अर्थः विधिः विधिः ಅಂದ್ರೆ नियमः इति एकः प्रसिद्धः अर्थः अस्ति अपरः तर्हि प्रतिदिनं छात्रः संस्कृतव्याकरणं लिखेत् नियमरूपेण प्रतिदिनं सः छात्रः गृहमागत्य उपविश्य स्वग्रन्थे संस्कृतव्याकरणस्य लेखनं सः कुर्यात् एव नो चेत् दण्डः दीयते विधिः नाम रूल मस्ट माडलेबेकु इति अर्थः राधिका भगिनी अपरं वाक्यम् अर्थः स्पष्टः वा भगिनी राधिका भगिनी महोदय ನೀವ್ ಹೇಳಿದ್ ಏನ್ ಅರ್ಥ ಇತ್ತು ಮಾಡ್ಲೇಬೇಕು ಅಂತ ಅರ್ಥ ಇಲ್ಲ ಇಲ್ಲ ಹೌದು ಹೇಳಿದ್ದು ಮಹೋದಯ ನೀವ್ ಹೇಳಿದ್ದು ಬೇಕಾದ್ರೆ ಮಾಡ್ಬೋದು ಇಲ್ಲಾಂದ್ರೆ ಇಲ್ಲ ಇದು ಆಜ್ಞೆ ಆಜ್ಞೆ ಇದು ಆಜ್ಞೆ ಅಂತಲ್ಲ ಆಜ್ಞೆ ಅನ್ನೋದಕ್ಕೆ ಲೋಟ್ ಲಕಾರು ಆಜ್ಞೆ ಆಗುತ್ತೆ ನೀವಿದು ಮಾಡಿ ಲೋಟ್ ಲಕಾರ ಲಿಖತು ಅಂದ್ರೆ ನೀವು ನಾನು ಆಜ್ಞೆ ಕೊಡ್ತಾ ಇದ್ದೀನಿ ಇದು ನಿಯಮವನ್ನ ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಈ ರೀತಿ ಮಾಡ್ಲೇಬೇಕು ಅಂತ ಒಂದು ಉತ್ತಮ ವಿದ್ಯಾರ್ಥಿ ಅಂದ್ರೆ ದಿವಸ ಮನೆಗೆ ಬಂದು ವ್ಯಾಕರಣ ಬರಿಬೇಕು तदा एव सः उत्तमः छात्रः इति विधि इति अस्य अर्थः अपरं वाक्यं तदा अस्माकं मनसि स्पष्टं भवति विद्यार्थी प्रतिदिनं शब्दरूपाणि लिखेत् विद्यार्थी प्रतिदिनं शब्दरूपाणि लिखेत् साधु इतोपि वाक्यानि प्रतिभा भगिनी नागरत्ना भगिनी सत्यप्रेमा भगिनी अन्म्यूट् कृत्वा वाक्यं वदन्तु तदनन्तरं पुनः म्यूट् कुर्वन्तु नो चेत् प्रतिध्वनिः आयाति अहं प्रतिदिनं संस्कृतपाठं लिखेयम् एतत् वाक्यं सर्वे जनाः कदा वदन्ति यदा न्यू इयर् आगच्छति तदा ते प्रतिज्ञां कुर्वन्ति There's a little bit of echo and disturbance. Not sure. Is it that just me or someone else also is unable to hear? Now I'm not finding that echo. Are you still getting the echo? Nagaratna Bhagini, are you still finding the echo? Yes, I am still. It is still echoing for me. No, I'm not getting the echo. Earlier when Satyaprema Bhagini was unmute, that time the echo was more. Now it is not there. For me, that is my experience. Okay. So who told that sentence? You told that or Pratibha told that Ham Pratidinam I don't. It was me. So that's a nice usage, more like a making a statement to oneself at the beginning of a new year, like a new year promise. Iti kachit atma pratignya. Yes. Yes. Nan marilebeku. Haudu. Pratibha Bhagini. दिनं संस्कृतं लिखामः न अत्र विधिलिङ्ग लकारः विधिलिङ्ग लिखेयं तत्र अहम् इति भवेत् अहं लिखेयं सम्यक् महोदय अहं लिखेयम् इति साधु अहं लिखेयं प्रतिभा भगिनी वयं प्रतिदिनम् एक शब्दरूपं लिखेम पुनः वाक्यं वदतु वयं प्रतिदिनम् एकं शब्दरूपं लिखेम
यच्छेम। अस्तु, इतोपि एकं वाक्यं वदतु। प्रतिदिनम् इति मास्तु, त्यजतु तत् पदम्। नूतनं किमपि वाक्यं चिन्तयतु प्रतिभा भगिनी। वयं प्रातरुत्थाय एकं शब्दरूपं लिखेम। अस्तु, इदानीं प्रतिभा भगिन्याः एव अवसरः। नूतनं क्रियापदं किमपि वदतु भगिनी। अहं दर्शयामि। यच्छामः। धा धातु। अस्तु, दानि किञ्चित् कष्टाय भवति। यच्छामि इति स्वीकुर्मः। यच्छामि, दादानु। किन्तु दाने ददौ। अस्तु, लट् लकारे रूपाणि एकवारं वाचयित्वा तदनन्तरं वाक्यानि। यच्छति, यच्छतः, यच्छन्ति। यच्छसि, यच्छतः, यच्छथ। यच्छामि, यच्छावः, यच्छामः। अहं मम पाठ्यपुस्तकं मम मित्राय यच्छामि। साधु, अहं पाठ्यपुस्तकं मित्राय यच्छामि। मनोज महोदयः अस्माकं कृते बहूनि सम्यक् रीत्या पाठक्रमं यच्छति। तद् वाक्यम् अहं लिखामि। मनोज महोदयः बहूनि पाठ्यक्रमम् अस्माकं कृते सम्यक् यच्छति। अत्र कः दोषः? अत्र दोषः अस्ति वा? प्रतिभा भगिनी, श्रूयते वा? वयं न श्रोतुं शक्नुमः। प्रतिभा भगिनी, भवत्याः ध्वनिः न श्रूयते। Request to unmute. प्रतिभा भगिनी, क्षम्यतां महोदय। अधुना श्रूयते वा? अधुना श्रूयते। अत्र कः दोषः? अहं न श्रोतुं न शक्नोमि। अधुना मम ध्वनिः श्रूयते वा? श्रूयते महोदय। अत्र मम वाक्यं दृश्यते वा? लिखितं वाक्यं। मनोज महोदयः बहूनि पाठ्यक्रमम् अस्माकं कृते सम्यक् यच्छति। अत्र कः दोषः? बहूनि इति नपुंसकलिङ्गं बहुवचनं, किन्तु पाठ्यक्रमम् इति एकवचनं। तर्हि अत्र दोषः जातः। पाठ्यक्रमाणि इति क्रमाणि, किन्तु पाठ्यक्रमः इति पुल्लिङ्गपदं। क्रमाः बहुवचनं। तर्हि क्रमान् इति भवेत्। महोदय, बहवः इति वक्तुं शक्यते वा? पाठ्यक्रमाः इदानीम् अत्र मनोज महोदयः यच्छति, प्रथमा विभक्तिः। अत्र द्वितीया विभक्तिः भवेत्। किं पदार्थं यच्छति? पाठ्यक्रमं, बहुवचने पाठ्यक्रमान् इति।
आम् आम् कति पाठ्यक्रमान् इति प्रश्नः। तर्हि अत्र बहून् पाठ्यक्रमान्, आम् बहून् पाठ्यक्रमान् अथवा पाठ्यक्रमम्, आम् आम् बहुपाठ्यक्रमम् अथवा बहून् पाठ्यक्रमान्। अवगतं महोदय। अवगतं वा? अस्तु, किञ्चित् अग्रे गच्छामः अधुना। लृट् लकारः, अत्र रूपाणि एकवारं श्रावयतु भगिनी, तदनन्तरं वाक्यरचना। न शृण्मः, भवत्याः ध्वनिं न शृण्मः, अहं न श्रोतुं शक्नोमि। प्रतिभा भगिनी। महोदय अधुना श्रूयते। क्षम्यतां महोदय, मम किञ्चित् विलम्बः अभवत्। अन्यत् एकवारं वदतु महोदय। लृट् लकारस्य रूपाणि वक्तव्यानि भवत्या। भवती वक्तुं शक्नोति वा अधुना? एतत् भविष्यति इति एव किल? तद्वत् एव अत्र अस्ति, दास्यति, दास्यतः दास्यन्ति। दृश्यते वा मम स्क्रीन् मध्ये? आम् आम् सम्यक् दृश्यते महोदय। तर्हि एकवारं सर्वाणि रूपाणि एकवारं वदतु। दास्यति, दास्यतः, दास्यन्ति, दास्यति, दास्यथः, दास्यथ, दास्यामि, दास्यावः, दास्यामः। वाक्यद्वयं वा वाक्यत्रयं वा? आवाम् अग्रिममासे सेवार्थं वित्तं दास्यावः। किं दास्यावः? सेवार्थे वित्तं दास्यावः। वित्तम्, अस्तु, वित्तं साधुवाक्यम्। इतोपि एकं वाक्यम्। यूयं सर्वे एकवाक्यं श्वः दास्यथ। अस्तु, श्वः दास्यथ। साधु। अस्तु, इदानीं नागरत्ना भगिनी, लोट् लकारस्य रूपाणि। नागरत्ना भगिनी। महोदय, which one? अयच्छत्? लोट् लकारः। कर्तरि। यच्छतु। Sorry, okay. यच्छतात्, यच्छताद्, यच्छतु, यच्छतां, यच्छन्तु, यच्छतात्, यच्छतात्, यच्छतां, यच्छत, यच्छामि, अत्र यच्छतं, यच्छतं, पुनश्च अत्र यच्छत हलन्तं नास्ति। यच्छत, यच्छानि, यच्छाव, यच्छाम। इदानीम् अहं पदं वदामि, तत् पदम् उपयुज्य वाक्यं वक्तव्यं। यच्छन्तु। It's very hard for me to listen to you. It's so much of disturbance. Sorry. Yachantu. They
पुस्तकानि पठ प- पठा no, I'm sorry, I didn't क्षम्यतां महोदय, I'm not able to get it. ते पुस्तकानि यच्छन्तु. ते पुस्तकानि यच्छन्तु, yes, but ते पुस्तकानि to the students, give it to the students. एकवचने छात्राय. छात्रं छात्राय चतुर्थी छात्राय, विभक्ति. हाँ, छात्राय, बहुवचने छात्रेभ्यः. हाँ, ते छात्रेभ्यः पुस्तकानि यच्छन्तु. द्वितीयं पदं यच्छानि. अहं यच्छामि. What is the meaning of that sentence? Aham yachchani. I wish to. I wish to give. Shall I give? You're just asking yourself. May I give? Yeah. Very good. Okay. Idanim lang lakarah. रूपाणि वक्तव्यानि. अयच्छत्, अयच्छताम्, अयच्छन्. I have to read. Okay. Ayachat, ayachata, ayachada, ayachatam, ayachan, ayachaha, ayachatam, ayachata, ayacham, ayachava, ayacham. अयच्छताम्. Sorry? वाक्यम्. अयच्छताम्. एतद् Ayachatam. Okay. I wish to cook. अत्र लङ्लकारः. लङ्लकारस्य कः अर्थः? भूतकालः. Bhutakala. Okay. I like to cook. Okay. Aham. Ayacham, yes, but like, I mean, to cook. अत्र कुक् इति नास्ति. दाने, गिव्. अयच्छताम् इत्यस्य अर्थः, अयच्छत् इत्यस्य अर्थः गेव् इति. ओके. रामः पुस्तकम् अयच्छत्. अयच्छताम् इति पदम् उपयुज्य. अयच्छताम्. तौ फले तौ कङ्कणम् अयच्छताम्. कस्मै? कस्मै? लता. तौ कङ्कणं लता. ओके. लतायै. विभक्तिः किं भवति? लता, लतायै. लतायै. तौ कङ्कणं लतायै अयच्छताम्. उत्तमम्. इदानीं राधिका भगिनी, विधिलिङ् लकारः.
I think Radhika Bhagini left. I saw Oh, is her it? notification. न Radhika Bhagini अस्ति. Oh, Radhika Radhika Bhagini Bhagini asti. श्रूयते वा? अस्ति. राधिका भगिनी अस्तु तर्हि प्रतिभा भगिनी भवति पुनः विधिलिङ्गलकारः. नमस्ते महोदय, अहमस्मि. प्रतिभा भगिनी भवती वदतु. विधिलिङ्गलकारः. कृपया दर्शयतु महोदय. दृश्यते वा? प्रथमं यच्छेत्, यच्छेतां, यच्छेयुः, यच्छेः, यच्छेतं, यच्छेत, यच्छेयं, यच्छेव, यच्छेम. यच्छेम एकं वाक्यं. यच्छेम. दीनजनाय वस्त्रं वित्तं च यच्छेम. साधु. यच्छेः. यच्छेः तत्र त्वम् इति पदस्य प्रयोगः. श्रूयते प्रतिभा भगिनी? अत्र भवान् इति उपयोगं न करणीयं किल, त्वमेव करणीयं वा? भवान् इति उपयुज्य चेत् प्रथमपुरुषः एव यच्छेत् इत्येव. महोदय, अहं भिक्षुकायै अन्नं यच्छेयम्. वाक्यद अर्थ ಏನು? ಭಿಕ್ಷುಕನಿಗೆ ಅನ್ನ ಕೊಟ್ಟೆ. ಕೊಟ್ಟೆ ಅಂತಲ್ಲ, ಇದು ವಿಧಿಲಿಂಗ ಲಕಾರ. ಕೊಡಬೇಕು. ಕೊಡಬೇಕು. ಉತ್ತಮ. ಸಾಧು. अहं पुत्राय भगिनी अहं ಬೇಡ, ಯಚ್ಚೇಹೆ ತ್ವಂ ಅಂತ ಒಂದು ವಾಕ್ಯ ಹೇಳಿ. यच्छेत्. यच्छेहे मध्यम पुरुषः. यच्छेहे. यच्छेय. अवां यच्छेहे त्वं त्वं ಅಂತ ಪದವನ್ನು ಉಪಯೋಗಿಸಿ ವಾಕ್ಯವನ್ನು ಹೇಳಿ. त्वं भिक्षुकायै धनं यच्छेयः. यच्छेहे. यच्छेहे. उत्तमं. साधु. प्रतिभा भगिनी यच्छेयुः. राजानः प्रजाय सम्पदं यच्छेयुः. लिखामि एतद् वाक्यं. राजानः प्रजाय किं यच्छेयुः? कम्बळान् यच्छेयुः. क्षम्यतां, न श्रुतवान् सम्यक्. कम्बळान् महोदय, कम्बळान् यच्छेयुः. राजानः प्रजाय सम्पदं यच्छेयुः. सम्पदं यच्छेयुः. अस्मिन् वाक्ये एकः दोषः अस्ति. सः दोषः कुत्र अस्ति? अत्र अस्ति.
तर्हि दोषः निवारणीयः। कः दोषः अत्र? प्रजा इति स्त्रीलिङ्गं पदम्। तर्हि चतुर्थी विभक्ति प्रजायै, प्रजायै इति भवति। प्रजायै इति साधुरूपम्। राजानः प्रजायै सम्पदं यच्छेयुः। अस्तु। सम्पदं मीन् क्या महोदय अर्थं किम्? सम्पदम् इत्युक्ते धनम् इत्येव अर्थः। अत्र सम्पत् सम्पत्सु सम्पत्तु। संस्कृते सम्पत् इति शब्दः स्त्रीलिङ्गे अस्ति। तस्य द्वितीया विभक्तिः एकवचनं रूपम् अस्ति सम्पदम्। द्वितीया विभक्तिः एकवचनं रूपम् अस्ति सम्पदम्। अत्रापि एकवारं दर्शयामि। सम्पत् शब्दः पुनः अत्र कश्चन क्लेशः। अत्र दृश्यते वा शब्दरूपाणि? सम्पद् इत्युक्ते धनसमृद्धिः। सम्पत् सम्पद्, सम्पदौ सम्पदः, सम्पदम् इति द्वितीया विभक्ति रूपं। सम्पदं सम्पदौ सम्पदः, सम्पदा सम्पद्भ्यां सम्पद्भिः, सम्पदे सम्पद्भ्यां सम्पद्भ्यः, सम्पदः सम्पद्भ्यां सम्पद्भ्यः, सम्पदः सम्पदोः सम्पदां, सम्पदि सम्पदोः सम्पत्सु, ए सम्पद् ए सम्पत् ए सम्पदौ ए सम्पदः इति रूपाणि। सम्पद् दकारान्तः स्त्रीलिङ्ग शब्दः। दकारान्तः सम्पद् शब्दः स्त्रीलिङ्गः। अस्तु। अत्र अद्यतनं पाठम् अहं स्थगयामि। अहम् अत्र अद्यतनं पाठं स्थगयामि। अस्माकं प्रथमा परीक्षा कदा भविष्यति? August 2025. अस्माकम् इत्युक्ते अस्य गणस्य प्रथमा परीक्षा भविष्यति अक्टोबर् 4th। अस्माकं गणे पुनः अहं सूचनां लिखितवान्। We will have our first internal exam, practice exam on October 4th, which is our next class. So October 4th you will not have any class. On that day I will send you all the question paper. What is the syllabus for that? The syllabus is Praveshasya Sarvani Subhashitani. All the Subhashitas which we have practiced in Pravesha. Then the Shabdas, not all Shabdas, only till Lakshmi Shabda, which we have done. That is up to page number 203. Then the first chapter of Parichaya Pustakam, which is nothing but Punasmaranam. It is just a recap of which vibhakti in which meaning. And yeah, that is just first 4 to 5 pages of the Parichaya Pustakam. Based on that, we will have a practice test of about 50 marks. So that is on October 4th. So October 4th, you will not have class. But please, based on the syllabus shared, do it after October 4th. October 5th onwards, I will start the syllabus of Parichaya. In between, we will keep practice sentence formation using various dhatu rupani, using various shabda rupani for our continuous practice. क्षम्यतां महोदय, मम समीपे परिचयस्य पुस्तकः नास्ति। परिचय पुस्तकं कथं प्राप्तव्यं? Online. न समयः प्राप्तम्। अक्षरं don't worry. Online there are scanned books available of Parichaya. I will share it in the group. You can just download a PDF copy. उत्तमं महोदय। No, don't worry about it. So I tell Shanti mantra. Yes, Nagaratna Bhagini. Okay, we'll finish the Shanti mantra. Stop the And recording. then I'll stop recording. And then any other doubts we can take.
सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः